नमस्ते प्रिय प्रेक्षक अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः साङ्ख्ययोगमिति द्वितीय अध्यायात् समुद्धृतः 57तमः श्लोकः अहमत्र पठामि। यः सर्वत्रानभिस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। अथ श्लोकस्य पदच्छेदः। यः सर्वत्र अनभिस्नेहः तत्तत् प्राप्य शुभाशुभं न अभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। अथ श्लोकस्य अस्य अन्वयः। यः सर्वत्र अनभिस्नेहः तत्तत् शुभाशुभं प्राप्य न अभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। अथ श्लोकस्य सारांशः। यः कृष्णः अर्जुनं प्रति स्थितप्रज्ञस्य लक्षणमुक्त्वा ततः परम् अस्य प्रज्ञा कीदृशा भवति इति श्लोकेऽस्मिन् समर्थयति। यः सकलेषु विशेषस्नेहरहितः सन् शुभाशुभफलेषु अप्रशंस्यन् अनिन्दन् च उदासीनः दृढं भवति इति श्लोकस्य सारांशः। धन्यवादः।